समर्पयामि तौलभागतो नीलैर्जलनयन पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि ओम आपोहिष्टान्वयोपवहस्तानुभूज्ये तदातनः महेरणाय चक्षुषे यो वस्यपतमोरसः तस्य भाजयते नः उषतीरिव मातरः तस्मा अरङ्गमामवो यच्छिक्षयाय जन्मधः आपो जनयतः जनः महागणाधिपतये नमः शुद्धोदकेन स्नानं समर्पयामि स्तवयामि स्नानानन्तरं शुद्धः आचमनीयं समर्पयामि महागणाधिपतये नमः दिव्यवस्त्रार्थं पुष्पाणि समर्पयामि महागणाधिपतये नमः यज्ञोपवीतं परमं पवित्रं प्रजापतेयः सहजं पुरस्तात् आयुष्यमग्रं प्रतिमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः महागणाधिपतये नमः यज्ञोपवीतं समर्पयामि गन्धद्वारान्तरादर्शान्तपुष्टाङ्करीष्णीं ईश्वरीकं सर्वभूतानां तामिवोपक्वयेष्णीयं महागणाधिपतये नमः दिव्यश्रीचन्दनं समर्पयामि पुष्पैः पूजयामि अक्षतैः पूजयामि अक्षतलतो కొద్దిగా పూజ చేయండి నాయన ఓం సుముఖాయ నమః ఏకదంతాయ నమః కపిలాయ నమః గతికర్ణకాయ నమః లంబోదరాయ నమః వికటాయ నమః విఘ్నరాజాయ నమః గణాధిపాయ నమః సోమకేతవే నమః గణాధ్యక్షాయ నమః బాలచంద్రాయ నమః గజాననాయ నమః వక్రతుండాయ నమః శూర్పకర్ణాయ నమః హేరంబాయ నమః స్కందపూర్వజాయ నమః సర్వసిద్ధిప్రదాయకాయ నమః గజాననాయ నమః గణాధ్యక్షాయ నమః విఘ్నరాజాయ నమః विनायकाय नमः द्वैमधुराय नमः द्विमुखाय नमः प्रमुखाय नमः सुमुखाय नमः